नृत्यावसाने नटराजराजो ननादढक्कां नवपञ्चवारम् उद्धर्तुकामः सनकादिसिद्धान् एतद्विमर्शे शिवसूत्रजालम् अथ माहेश्वर सूत्राणि अ इ उण ऋ ऋक् ए ओं ऐ औच हयवरट लण यमगणनम झभई घढधश जबगड़दश ख फ छ ठ थ च ट तौ कपई श श सर हल इति माहेश्वराणि सूत्राणि अण आदि संज्ञार्थानि येषाम् अन्त्या इतः हकारादिषु अकारः उच्चारणार्थः लण् मध्ये त्वित् संज्ञकः